नमः। श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। अस्य श्रीललितासहस्रनामस्तोत्रमालामन्त्रस्य वशिन्यादिवाग्देवता ऋषयः अनुष्टुप् छन्दः श्रीललिता पराभट्टारिका महात्रिपुरसुन्दरी देवता ऐं बीजं क्लीं शक्तिः सौः कीलकम्। श्रीललिताम्बा प्रसादसिद्ध्यर्थे पारायणे विनियोगः। ध्यानम्। अरुणां।